शरदौ अन्ते देवाजरानशिखराजरसन्तनो नाम उदरासोजत्रवितरौ भवन्ति मानो मर्यारीरिकदायकन्दो आदित्यौरदितिरं दर्शमदिर्माता सविता समरः विश्वे देवा अदितिः पञ्चजना अदित्रजातमदित्रजनत्वम् ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः मरुत्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि यतो यतः समीहते ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पाशोभ्यः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु सकलोपद्रवशान्तिरस्तु चिन्तितमनोरथसिद्धिरस्तु सकलकामना परिपूर्णोऽस्तु सर्वे जनाः सुखिनो भवन्तु। देवता नमस्कारं श्रीमन्महा